सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। नमः सर्वेभ्यः संस्कृतानुरागिभ्यः मित्राणि भवतां सर्वेषां हार्दं हार्दं स्वागतं व्याहृत्य अधुना अहं कौटिल्यम् अर्थशास्त्रमिति ग्रन्थाधारेण 50 प्रश्नान् प्रस्तौमि। वस्तुतः कौटिल्यम् अर्थशास्त्रं यूजीसी नेट परीक्षायाः पाठ्यक्रमेऽपि वर्तते। एसएसबी पीजीटी परीक्षार्थिनां कृतेपि उपायाय कल्पते। पुनः तत्र ये +3 फाइनल इयर छात्राः वर्तन्ते अर्थात् स्नातक तृतीयवर्षे पठन्ति 5th सेमिस्टर् मध्ये अपि तत्र कौटिल्यम् अर्थशास्त्रमिति ग्रन्थः वर्तते। तर्हि सर्वेषां कृते महत् उपकाराय कल्पते अयं प्रयासः। भवन्तः ससावधानं सर्वानपि प्रश्नान् अवलोकयन्तु। प्रश्नस्य यदा उत्तरस्य आलोचना क्रियते तत्सर्वमपि भवद्भिः ससावधानम् अवलोकनीयं भवति। चलतु आरभामहे। तर्हि तत्र कौटिल्य अर्थशास्त्राधारेण अत्र 50 प्रश्नाः वर्तन्ते। तर्हि तत्र प्रथमः प्रश्नः अस्ति अर्थशास्त्रस्य रचयिता कः। वस्तुतः अत्र सरलाः प्रश्नाः कठिनाः प्रश्नाः अपि वर्तन्ते। परीक्षादृष्ट्या इमे प्रश्नाः निर्मिताः। सर्वेपि प्रश्नाः परीक्षायै उपयोगिनः वर्तन्ते। तर्हि तत्र अर्थशास्त्रस्य रचयिता कः वर्तते इति चेत् व्यासः, आपस्तम्भः, चाणक्यः, याज्ञवल्क्यः। तर्हि एतस्य सम्यक् उत्तरं भवति चाणक्यः। कौटिल्यः इति एतस्य अपरं नाम वर्तते। चाणकस्य पुत्र इति धिया तस्य नाम वर्तते चाणक्यः। अर्थशास्त्रे कति अधिकरणानि सन्ति? प्रमुखः प्रश्नः नेट परीक्षायामपि आगच्छति। अर्थशास्त्रे कौटिल्य अर्थशास्त्रे अधिकरणसंख्या का? तर्हि अर्थशास्त्रे अधिकरणानि वर्तन्ते 15 अधिकरणानि सन्ति। परिचयात्मकप्रश्नः वर्तते अयम्। अर्थशास्त्रे कति अध्यायाः सन्ति? अर्थशास्त्रस्य अध्यायसंख्या का? तर्हि तत्र अर्थशास्त्रे अध्यायः वर्तन्ते 50 उत्तर 150 सार्ध 100 तत्र अध्यायाः सन्ति। तदनन्तरं प्रश्नः अस्ति अर्थशास्त्रे कति प्रकरणानि सन्ति? अर्थशास्त्रस्य प्रकरणसंख्या का? तर्हि तत्र अध्यायेषु पुनः प्रकरणानि अपि वर्तन्ते। तत्र प्रकरणसंख्या वर्तते आहत्य 80+100 180 प्रकरणानि सन्ति। कौणपदन्तः कः? तत्र आरम्भे एव कौटिल्येन पूर्वाचार्याणां नामानि स्वीकृतानि। तर्हि कौणपदन्तः वर्तते। अमात्यनियुक्तिप्रसङ्गे तत्र कौणपदन्तस्य उक्तिः वर्तते। तर्हि कौणपदन्तः कः अस्ति? कौणपदन्तः भीष्मः, इन्द्रः, उद्धवः, नारदः। वस्तुतः कौणपदन्तः वर्तते भीष्मः। भीष्मस्य नाम वर्तते कौणपदन्तः अर्थशास्त्रे। तत्र इन्द्रस्य कृते उक्तमस्ति बाहुदन्तीपुत्रः। पुनः तत्र उद्धवस्य कृते उक्तमस्ति वातव्याधिः। पुनः नारदस्य कृते उक्तमस्ति पिशूनः। तदनु प्रश्नः अस्ति अर्थशास्त्रे कति श्लोकाः वर्तन्ते? कौटिल्य अर्थशास्त्रस्य श्लोकसंख्या का? तर्हि तत्र श्लोकसंख्या वर्तते 6000 श्लोकाः 6000 श्लोकाः तत्र सन्ति। अर्थशास्त्रस्य प्रथमम् अधिकरणं वर्तते। एवं प्रश्नः अवश्यम् आगन्तुम् अर्हति। तर्हि तत्र अधिकरणानि यानि सन्ति 15 अधिकरणानि क्रमशः अस्माभिः स्मरणीयानि। तर्हि तत्र प्रथमम् अधिकरणं किम् अस्ति? तन्त्रयुक्तिः, साङ्ग्रमिकं, विनयाधिकारिकं, मण्डलयोनि। तर्हि एतस्य सम्यक् उत्तरं भवति विनयाधिकारिकम् इति प्रथमम् अधिकरणं वर्तते। अर्थशास्त्रस्य अन्तिमम् अधिकरणं वर्तते। अन्तिमम् अधिकरणं किम्? तर्हि अन्तिमम् अधिकरणमस्ति तन्त्रयुक्तिः। तन्त्रयुक्तिः अन्तिमम् अधिकरणं वर्तते। तत्र अध्यक्षप्रचारं यदस्ति द्वितीयम् अधिकरणं, धर्मस्थीयं तृतीयम् अधिकरणं वर्तते। एतद् अस्माभिः स्मरणीयं। तर्हि तन्त्रयुक्तिः वर्तते अन्तिमम् अधिकरणं। चाणक्यस्य कालः कः? तर्हि यतोहि एतेषां तत्र मतभेदः वर्तते आचार्याणां, तथापि चाणक्यस्य कालः अस्माभिः 4th शताब्दी इति स्वीक्रियते। कौटिल्यमतेन कति विद्याः वर्तन्ते?
तर्हि तत्र विद्यासमुद्देशः इति विनयाधिकारिके वर्तते। तर्हि तत्र कति विद्याः एतेन कौटिल्येन स्वीक्रियन्ते? तर्हि तत्र कौटिल्यमतेन एका एव विद्या वर्तते। क्षम्यतां, तत्र कौटिल्यमतेन चतस्रः विद्याः गृह्यन्ते। तर्हि ताः विद्याः काः? अन्वीक्षिकी, त्रयी, वार्ता, दण्डनीतिश्चेति चतस्रः एव विद्याः कौटिल्यमतेन वर्तन्ते। तर्हि एतस्य सम्यक् उत्तरं भवति चतस्रः। औशनसाः कति विद्याः मन्वते? तर्हि औशनसाः नाम के? शुक्राचार्यस्य अनुयायिनः ये भवन्ति ते औशनसाः। तर्हि तेषां मतानुसारं कति विद्याः सन्ति? तर्हि ते एकाम् एव विद्यां मन्वते। तर्हि एतस्य उत्तरं भवति एका एव विद्या, दण्डनीति इति एकामेव विद्यां स्वीकुर्वन्ति औशनसाः। के वार्ता दण्डनीतिश्च द्वे विद्ये स्वीकुर्वन्ति? अर्थात् केषां मतानुसारं विद्या द्विविधा, वार्ता पुनः दण्डनीति। तर्हि एतस्य सम्यक् उत्तरं भवति बार्हस्पत्याः अर्थात् बृहस्पतेः अनुयायिनः तत्र द्वे एव विद्ये स्वीकुर्वन्ति, वार्ता दण्डनीतिश्चेति। तर्हि एतस्य सम्यक् उत्तरं भवति बार्हस्पत्याः। तदनु प्रश्नः अस्ति, अर्थशास्त्रे के त्रयीं संवरणमात्रं मन्वते? अर्थात् त्रयीं विद्यत्वेन न स्वीकुर्वन्ति, त्रयीं संवरणमात्रं लोकयात्राविदः इति वदन्ति के? तर्हि एतस्य सम्यक् उत्तरं भवति बार्हस्पत्याः। सर्वविद्यानां प्रदीपः वर्तते। तत्र प्रदीपः सर्वविद्यानाम्, उपायः सर्वकर्मणाम्, आश्रयः सर्वधर्माणां, शश्वतान्वीक्षिकी मता इति कौटिल्य अर्थशास्त्रे एव उक्तं वर्तते। तर्हि सर्वविद्यानां प्रदीपः पुनः सर्वधर्माणाम् आश्रयः अन्वीक्षिकी वर्तते। अत्र एवं प्रश्नः भवितुमर्हति, सर्वधर्माणाम् आश्रयः, तदपि लिखन्तु। तदनु प्रश्नः अस्ति, त्रयां कः वेदः न गण्यते? सरलः प्रश्नः अस्ति। तर्हि तत्र वेदत्रयी वर्तते, त्रयां कस्य गणना न भवति? अथर्ववेदस्य गणना न भवति। अनन्तरं प्रश्नः अस्ति, नयापनयौ कुत्र वर्तेते? प्रमुखः प्रश्नः, इम्पोर्टेण्ट् वर्तते। नय पुनः अपनय, सुशासनं दुशासनविषये कुत्र उक्तम् अस्ति? तर्हि नयापनयौ दण्डनीत्याम् अन्तर्भवतः कुत्र वर्तेते? दण्डनीत्याम् एव। तदनु प्रश्नः अस्ति, अर्थानर्थौ कुत्र वर्तेते? अर्थ पुनः अनर्थ विषये कुत्र वर्णना अस्ति? अर्थ अनर्थौ कुत्र? वार्तायां वर्तेते। तर्हि एतस्य सम्यक् उत्तरं भवति वार्तायां। धर्माधर्मौ कुत्र वर्तेते? एतत् पश्यतु, प्रश्नः समानः, परन्तु किमर्थम् अहम् एवं कृतवान्? भवन्तः नोट् रूपेण लेखितुं शक्नुवन्ति। तर्हि धर्माधर्मौ कुत्र वर्तेते? धर्माधर्मौ त्रय्यां वर्तेते। तत्र वर्णधर्म आश्रमधर्माणां विषये तत्र उक्तमस्ति त्रय्यां। तर्हि धर्माधर्मौ त्रय्यां वर्तेते। सांख्यं योगः लोकायतं च कुत्र अन्तर्भवति? लोकायतम् इति दर्शनं वर्तते, नास्तिकदर्शनं। तर्हि कुत्र वर्तते? सांख्यं योगः लोकायतं च कुत्र अन्तर्भवन्ति? अन्वीक्षिक्याम् अन्तर्भवन्ति। कस्यां सर्वविद्यारम्भाः प्रतिबद्धाः वर्तन्ते? सर्वविद्यारम्भाः प्रतिबद्धाः कुत्र? तर्हि एतस्य सम्यक् उत्तरं भवति दण्डनीत्यां। दण्डनीत्यां सर्वविद्यारम्भाः प्रतिबद्धाः वर्तन्ते। ब्राह्मणस्य धर्मः न वर्तते। अध्यापनं, याजनं, प्रतिग्रहः, शस्त्राजीवो। तर्हि शस्त्राजीवो भूतरक्षणम् इति कस्य वर्तते? तत्र क्षत्रियस्य धर्मः अस्ति, ब्राह्मणस्य न वर्तते। शूद्रस्य धर्मः न वर्तते। द्विजातिशुश्रूषा, वाणिज्या, वार्ता, कारुकूशिलवकर्म। तर्हि वाणिज्य इति शूद्रस्य कर्म नास्ति, तत्र वाणिज्य वैश्यस्य धर्मः वर्तते। तत्र वैश्यस्य अपि कृषि, पशुपाल्ये, दानम्, अध्ययनं, यजनम् एतत् सर्वं तत्र अन्तर्भवति, परन्तु वाणिज्य शूद्रस्य धर्मः नास्ति। देवपितृतिथिभृत्येषु त्यागः शेषभोजनं च कस्य धर्मः? ब्रह्मचारिणः, गृहस्थस्य, वानप्रस्थस्य, परिव्राजकस्य। तर्हि एतस्य सम्यक् उत्तरं भवति गृहस्थस्य। गृहस्थः अन्तिमे भोजनं करोति। आदौ देवता, पिता, अतिथि, भृत्येषु तत्र भोजनं दत्वा अनन्तरं सः भुङ्क्ते। तर्हि एतस्य सम्यक् उत्तरं भवति गृहस्थस्य धर्मः। तदनन्तरं प्रश्नः अस्ति, ब्रह्मचर्य भूमौ शय्या जटाजीनधारणं
कस्य धर्मः वर्तते? तर्हि भूमौ शय्या जटाजीनधारणं ब्रह्मचर्यम् एतत् सर्वं कस्य? वानप्रस्थस्य धर्मः अस्ति। तर्हि एतस्य सम्यक् उत्तरं वानप्रस्थस्य। स्वाध्यायो अग्निकार्याभिषेकौ कस्य धर्मः? आश्रमधर्मस्य एव प्रश्नः। तर्हि स्वाध्यायः यदि आगच्छति, स्वाध्यायः आगच्छति चेत् ब्रह्मचारिणः धर्मः अस्ति। अग्निकार्याभिषेकौ इति स्वाध्यायः अग्निकार्याभिषेकौ, तत्र होम अग्नि इत्यादिकानां तत्र कर्मसम्पादनं क्रियते ब्रह्मचारिणा। तदनु परिव्राजकस्य धर्मः नास्ति। परिव्राजकः इत्युक्ते किं? सन्न्यासी। सन्न्यासिनः धर्मः न वर्तते। संयन्तेन्द्रियत्वं, सङ्गत्यागः, ऋतुगामित्वं, भैक्ष्यं। तर्हि एतस्य सम्यक् उत्तरं भवति ऋतुगामित्वं। ऋतुगामित्वं गृहस्थस्य धर्मः वर्तते। तत्र वैवाह्यं ऋतुगामित्वम् एतत् सर्वं वर्तते कस्य? गृहस्थस्य, न तु परिव्राजकस्य। तर्हि एतस्य सम्यक् उत्तरं ऋतुगामित्वं। धान्यपशुहिरण्यकुप्यविशिष्टप्रदानात् औपकारिकी का? पश्यतु, विद्यानां तत्र लक्षणं दृष्ट्वा अस्माभिः ज्ञातव्यं। धान्यं, पशु, हिरण्य, कुप्य। कुप्य नाम तत्र खनिजसम्पदानि भवन्ति खलु, सम्पदः, खनिजसम्पदः वर्तन्ते, ताः तत्र कुप्यविषये अन्तर्भवन्ति। माइन्स् इति वयं वदामः। धान्य, पशु, हिरण्य, कुप्य विशिष्टप्रदानात् औपकारिकी विद्या वर्तते। का? वार्ता विद्या वर्तते। चतुर्णां वर्णाश्रमाणां स्वधर्मस्थापनात् औपकारिकी। तत्र वर्णानाम् आश्रमाणां स्वधर्मस्थापनात् औपकारिकी वर्तते। का विद्या? त्रयी विद्या। तत्र त्रय्यां तत्र चतुर्णां वर्णानां धर्मः पुनः आश्रमाणां धर्मविषये उपस्थापना वर्तते। अन्वीक्षिकी त्रैवार्तानां योगक्षेमसाधनः वर्तते। एतत् प्रमुखः प्रश्नः अयं वर्तते। अन्वीक्षिकी त्रैवार्तानाम् अर्थात् अन्वीक्षिक्याः त्रय्याः वार्तायाः च अपि नाम तिसॄणां विद्यानां तत्र योगक्षेमसाधनः कः? दण्डः। दण्डनीतिः न वर्तते। अलब्धलाभार्था, लब्धपरिरक्षणी, रक्षितविवर्धिनी, वृद्धविनाशिनी। तर्हि एतस्य सम्यक् उत्तरं भवति वृद्धविनाशिनी। वृद्धविनाशिनी न वर्तते। अर्थात् एते त्रयः विकल्पाः दण्डनीतौ वर्तन्ते। अर्थात् दण्डनीतिः अलब्धलाभार्था वर्तते, लब्धपरिरक्षणी वर्तते, रक्षितविवर्धनी वर्तते, परन्तु वृद्धविनाशिनी न वर्तते। अर्थात् वृद्धे सति पुनः विनाशं न याति। कस्याम् आयत्ता लोकयात्रा? पश्यतु, कस्याम् आयत्ता लोकयात्रा? तर्हि तत्र अन्वीक्षिक्यां त्रय्यां वार्तायां दण्डनीत्यां, तत्र दण्डनीत्याम् एव आयत्ता लोकयात्रा भवति। लोकयात्रा आयत्ता भवति। तर्हि एतस्य सम्यक् उत्तरं भवति दण्डनीत्यां। कस्याः अतिक्रमे लोकः संकरात् उच्छिद्यते? तत्र कस्याः विद्यायाः अतिक्रमणे लोकः संकरात् उच्छिद्यते इति। अर्थात् यदि कस्याः विद्यायाः पालनं न क्रियते अस्माभिः, तर्हि अयं लोकः तत्र संकरतां याति। तर्हि एतस्य सम्यक् उत्तरं भवति त्रय्याः। त्रय्याः अतिक्रमे लोकः संकरात् उच्छिद्यते। कीदृशः दण्डः पूज्यः? तर्हि कौटिल्यमतेन तत्र यथार्हः दण्डः पूज्यः वर्तते। कौटिल्यमतेन कीदृशः दण्डः भूतानि उद्वेजयति? तर्हि तत्र भूतानाम् उद्वेजनीयः वर्तते। कीदृशः दण्डः? तत्र तीक्ष्णदण्डः भूतानाम् उद्वेजनीयः भवति। तत्र मृदुदण्डः परिभूयते, परन्तु यथार्थदण्डः पूज्यः। अर्थशास्त्रे विद्यासमुद्देशः कुत्र वर्तते? कस्मिन् अधिकरणे तत्र विद्यासमुद्देशः वर्तते? तर्हि एतस्य सम्यक् उत्तरं भवति विनयाधिकारिके। प्रथमे एव अधिकरणे विद्यासमुद्देशः, विद्याविषयकविचारः वर्तते। कृषि, पशुपाल्ये, वाणिज्या च कुत्र अन्तर्भवन्ति? कृषि, पशुपाल्ये, वाणिज्या च तत्र वार्तायाम् अन्तर्भवन्ति। कृषि, पशुपाल्ये, वाणिज्या च वार्ता। अर्थशास्त्रानुसारेण विनयः कतिविधः? तत्र विनयस्य भेदद्वयं वर्तते अर्थशास्त्रे। तत्र विनयद्वयं किं किं? तत्र कृतकः, स्वाभाविकरूपेण विनयः यत्र आगच्छति कृत्रिमरूपेण, पुनः कृतकः तत्र स्वाभाविकः इति। पुनः वदामि, तत्र कृतकः विनयः कृत्रिमरूपेण
विनयसम्पादनं क्रियते, परन्तु स्वाभाविकः इत्युक्ते स्वयमेव स्वाभाविकरूपेण विनयः सम्भवति। तर्हि तत्र द्विविधः विनयः वर्तते। विनयमूलः दण्डः वर्तते खलु, प्राणभृतां योगक्षेमवहः भवति। विद्याविनयहेतुः वर्तते। विद्याविनयहेतुः कालजयः, धर्मजयः, इन्द्रियजयः, विषयजयः। तर्हि तत्र विद्याविनयहेतुः वर्तते इन्द्रियजयः। जन्मेजयः कस्मात् विनष्टः? पश्यतु, तत्र अरिषड्वर्गविषये अस्माभिः पठ्यते कौटिल्यर्थशास्त्रे। काम, क्रोध, लोभ, मान, मद, हर्ष इत्यादयः षट् अरयः सन्ति अस्माकं शरीरे। तर्हि तेषाम् अरीणाम् उपरि अस्माभिः कथं जयः प्राप्तव्यः इति तत्र उक्तं वर्तते विद्याविनयहेतुना। परन्तु तत्र कानिचन उदाहरणानि प्रदत्तानि। जन्मेजयः यः राजा आसीत् सः कस्मात् विनष्टः? कोपात्, कामात्, लोभात्, हर्षात्। तर्हि एतस्य सम्यक् उत्तरं भवति कोपात्। एवमपि प्रश्नः भवितुमर्हति, अथवा एतादृशः अपि प्रश्नः भवितुमर्हति, एतेषु कोपात् कः विनष्टः? तर्हि तत्र भिन्नभिन्ननामानि भवन्ति। पुरुरवा, रावण, अनन्तरं वातापि, तदनन्तरं जन्मेजय। तर्हि जन्मेजय कोपात् विनष्टः। कौटिल्यमतेन चतुर्षु पुरुषार्थेषु प्रधानं वर्तते। अस्माभिः एतद् अवश्यं ज्ञातव्यं। तत्र धर्मार्थकाममोक्षेषु प्राधान्येन किं स्वीक्रियते? अर्थः एव स्वीक्रियते। अर्थशास्त्रम् अस्ति अतः। सहाध्यायिनः अमात्यान् कुर्वीत। अमात्यनियुक्तिप्रसङ्गे केषाञ्चित् मतं वर्तते। तर्हि तत्र सहाध्यायिनः राजा यैः सह पठितवान्, अर्थात् ये तस्य सहाध्यायिनः आसन्, क्लास्मेट्स् इति वदामः, ते एव अमात्याः भवेयुः, तान् एव अमात्यान् कुर्वीत इति कस्य मतं वर्तते? कः ब्रूते? विशालाक्षः, पिशूनः, वातव्याधिः, भारद्वाजः। तर्हि एतस्य उत्तरं भवति भारद्वाजः। भारद्वाजस्य मतेन सहाध्यायिनाः अमात्यान् कुर्वीत राजा। नीतिविदः नवान् अमात्यान् कुर्वीत इति ब्रूते। नीतिविदः जनान्, नवान् नूतनान् जनान् अमात्यान् कुर्वीत, अमात्यरूपेण नियुक्तिं कुर्वीत इति कस्य मतं? विशालाक्षः, पिशूनः, वातव्याधिः, भारद्वाजः। तर्हि तत्र नीतिविदः नवान् अमात्यान् कुर्वीत इति वातव्याधिः वर्तते, वातव्याधिः वदति। तर्हि वातव्याधिः कः? उद्धवः। तर्हि तस्य सम्यक् उत्तरं भवति वातव्याधिः। कार्यसामर्थ्याधिः पुरुषसामर्थ्यं कल्पते इति कस्य मतं? पश्यतु, सर्वेषाम् अमात्यनियुक्तिमतं नाम अधिगम्य तदनन्तरम् अन्ते एव कौटिल्यः स्वमतम् उपस्थापयति। विभाज्य अमात्यविभवं देशकालौ च कर्म च अमात्या सर्व एवैते कार्यास्युर्नतु मन्त्रिणः। परन्तु तत्र साक्षात् उक्तमस्ति कार्यसामर्थ्यातिः पुरुषसामर्थ्यं कल्प्यते इति मतं कस्य अस्ति? कौटिल्यस्य मतं वर्तते। अर्थात् यदि कश्चित् पुरुषः सामर्थ्यं न वा इति अस्माभिः कथं ज्ञायते? कार्यसामर्थ्यात् एव ज्ञायते इति कौटिल्यस्य मतं वर्तते। गुप्तचरः कति प्रकारकः भवति? तर्हि तत्र गुप्तचरस्य भेदद्वयं वर्तते, द्विप्रकारकः वर्तते। तत्र स्थायी गुप्तचरः, पुनः क्रमणशीलगुप्तचरः। तत्र किं किं वर्तते इति लिखितुं भवन्तः शक्नुवन्ति। स्थायी गुप्तचरः वर्तते, पुनः क्रमणशील। तत्र स्थायी गुप्तचरस्य अपि तत्र पञ्चभेदाः सन्ति, पुनः क्रमणशीलगुप्तचरस्य अपि चत्वारः भेदाः सन्ति। आहत्य तत्र नवभेदाः गुप्तचरस्य नियुक्तिप्रसङ्गे नवभेदाः तत्र भवन्ति। कर्षकवेषेण प्रवृत्तः गुप्तचरः, कृषकरूपेण यदि प्रवृत्तः भवति गुप्तचरः, तर्हि तस्य नाम किं भवति? कापाटिकः, तापसः, उदास्थितः, गृहपातिकः। तर्हि एतस्य उत्तरं भवति गृहपतिकः, कृषकवेषेण यदि आगच्छति। पुरोहितेन अमात्यानां शौचाशौच्य ज्ञानं वर्तते। तत्र शौचाशौच्य इति भवति। शौच अशौच ज्ञानं यदि परीक्षते केन? पुरोहितेन, तर्हि तत्र किमुच्यते? सा उपधा धर्मोपधा, अर्थोपधा, कामोपधा, भयोपधा। यदि पुरोहितद्वारा अमात्यानां शौचाशौच ज्ञानं परीक्षते, तर्हि तत्र
धर्मोपधा भवति। पुरोहितेन यदि परीक्ष्यते तर्हि धर्मोपधा, सेनापतिद्वारा यदि परीक्ष्यते तर्हि अर्थोपधा। अनन्तरं तत्र सन्न्यासिनिवेशधारी यदि गुप्तचरी तत्र परीक्ष्यते तर्हि कामोपधा। अनन्तरं राज्ञः समीपवर्ती कश्चन यदि कपटवेशधारी गुप्तचरः तत्र गच्छति तर्हि तत्र भयोपधा इति अस्माभिः उच्यते। तर्हि अत्र साक्षात् उक्तमस्ति, पुरोहितेन यदि अमात्यानां शौचज्ञानं परीक्ष्यते तर्हि तत् किमुच्यते, धर्मोपधा इति उच्यते। कौटिल्यमतेन राज्यस्य कति अङ्गानि वर्तन्ते, तर्हि राज्याङ्गानि कति, तत्र कौटिल्यमतेन राज्यस्य 7 अङ्गानि वर्तन्ते। राजा, अमात्यः, जनपदः, दुर्गः, कोशः, दण्डः, सेना इति तत्र 7 अङ्गानि सन्ति। प्रश्नः अवश्यम् आगन्तुम् अर्हति 7 अङ्गेषु। कौटिल्यमतेन मन्त्रिपरिषदि कति पुरुषाः भवेयुः, 12, 16, 20, 4। तर्हि तत्र कौटिल्यमतेन मन्त्रिपरिषदि तत्र 4 पुरुषाः भवन्ति, यथा मन्त्री, पुरोहितः, सेनापति, युवराज इति। तत्र मन्त्रिपरिषदि 4 एव पुरुषाः तत्र भवन्ति कौटिल्यमतेन। 12 इति वदति मनु, बृहस्पतिमतेन 16, अनन्तरं शुक्राचार्यमतेन 20, कौटिल्यमतेन 4। अमात्यसम्पदोपेतः दूतः कीदृशः, तर्हि तत्र दूतस्य 3 भेदाः तत्र वर्तन्ते। के ते भेदाः, निःसृष्टार्थः, परमितार्थः, शासनहरः। तर्हि अमात्यसम्पदोपेत अर्थात् अमात्यस्य यथा नाम तत्र गुणाः भवन्ति तथैव तादृशम् अमात्यसमानम् अधिकारं यदि प्राप्नोति तर्हि सः दूतः किमुच्यते, निःसृष्टार्थः दूतः इति कथ्यते। कौटिल्यार्थशास्त्रानुसारं दुर्गः कतिविधः, दुर्गस्य तत्र कतिविधत्वं वर्तते, तर्हि दुर्गः तत्र 4 वर्तते। तत्र औदकदुर्गः श्रेष्ठदुर्ग इति अस्माभिः उच्यते, अनन्तरं पार्वतदुर्गः, धान्वनदुर्गः, वनदुर्गः इति तत्र 4 दुर्गः उक्तम् अस्ति। एवं प्रकारेण तत्र सामान्येन 50 प्रश्नाः अस्माभिः आलोचिताः परीक्षादृष्ट्या, SSB PGT परीक्षादृष्ट्या, पुनः स्नातकस्तरस्य छात्राणां परीक्षादृष्ट्या, UGC नेट् परीक्षादृष्ट्या इमे प्रश्नाः उपयोगिनः वर्तन्ते। भवतां सर्वेषां कृते मदीयाः शुभकामनाः वितीर्य विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः। यदि भवन्तः इच्छन्ति तर्हि एतत् अन्येषां परीक्षार्थिनां कृते कृपया प्रेषयन्तु, येन सर्वेषाम् उपकारः भविष्यति। धन्यवादः।